नमः प्रियव्रतस्य प्रियपुत्रभूताद् आग्नीध्रराजादुदितो हिनाभिः त्वां दृष्टवान् इष्टदमिष्टिमध्ये तवैव तुष्ट्यै कृतयज्ञकर्मा अभिष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञा स्वतुल्यं सुतमर्थ्यमानः स्वयं जनिष्येऽहमिति ब्रुवाणः तिरोदधाः बर्हिषि विश्वमूर्ते नाभिप्रियायाम् अथ मेरुदेव्यां त्वमंशतो भूः वृषभाभिधानः आलोकसामान्यगुणप्रभावप्रभाविताशेषजनप्रमोदः त्वयि त्रिलोकी भृति राज्यभारं निधाय नाभिः सह मेरुदेव्या तपोवनं प्राप्य भवन्निषेवि गतः किलानन्दपदं पदं ते इन्द्रस्वदुत्कर्षकृतादमर्षाद् पवर्षनास्मिन् अजनाभवर्षे यदा तदा त्वं निजयोगशक्त्या स्ववर्षमेनत् व्यदधास्सुवर्षम् जितेन्द्रदत्तां कमनीं जयन्तीम् अथोद्वहन् आत्मरताश्रयोऽपि अजीजनस्तत्र शतं तनूजान् येषां क्षितीशो भरतोऽग्रजन्मा न वा भवन् योगिवरान् अवान्ये त्वपालयन् भारतवर्षखण्डान् सैका त्वशीतिस्तव शेषपुत्राः तपोबलात् भूसुरभूयमीयुः उक्त्वा सुतेभ्योऽथ मुनीन्द्रमध्ये विरक्तिभक्त्यन्वितमुक्तिमार्गम् स्वयं गतः पारमहंस्य वृत्तिम् अधा जडोन्मत्तपिशाचचर्याम् परात्मभूतोऽपि परोपदेशम् कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचार कृत्स्नाम् महीम् अहीनात्मरसाभिलीनः शयुव्रतम् गोमृगकाकचर्याम् चिरम् चरन्नाप्यपरम् स्वरूपम् दवाहृताङ्गः कुटकाचले त्वम् तापान् ममापा कुरुवातनाथा गोपिका जीवनस्मरणम् गोविन्दा गोविन्दा